अथ नवग्रह मंत्राः तत्रादौ सूर्यमंत्रः ओम आ कृष्णे नरजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेना देवो जाति भुवनानि पश्यन् चंद्रमन्त्रः ओम इमं देवा असवत्नगुं सुवद्धं महदे क्षेत्राय महदे ज्येष्ठ्याय महदे जानराज्यायेन्द्रस्येन्द्रियाय इमामा मुखिया बुद्धरामा मुखियै पुत्रमस्यै भीष एघभूमि राजा सोमोऽस्माकं ब्राह्मणानागुं राजा भौम मन्त्रः ओम अग्निर्मूर्धादिवः काकुत्पादेः पृथिव्या अयम् अपाग्गुं रेताग्गुं सिजिन्वदे बुधमन्त्रः ओम उद्वध्यस्वाग्ने प्रदिजा गृहीत्वमिष्टा पूर्ते सग्गुं सृजेधामयञ्च अस्मिन् सधस्थे अद्युत्तरस्मिन् विश्वे देवा जजमानश्च सीदत बृहस्पतिमन्त्रः ॐ बृहस्पते अतियदर्जो अर्हाद्विमद्विभाति क्रतुमज्जनेखो जद्देदयच्छवसरितप्रजा तदस्मा शुद्रवीणं देहि चिद्रम् उपयामगृहीतोऽसि बृहस्पतये त्वैष ते योनिर्बृहस्पतये त्वा अथ शुक्रमन्त्रः ॐ अन्नात् परिश्रुतो रसं ब्रह्मणाव्यापीमत्क्षत्रं पयः सोमं प्रजापतिः ऋतेन सद्यमिन्द्रियं विप्पानग्गुं शुक्रमन्धः इन्द्रस्येन्द्रियमिदं पयोमृतं मधु शनैश्चरमन्त्रः ॐ शन्नो देवि रविष्टाय आपो भवन्तु पीतये संयो रविश्रवन्तु नः राहुमन्त्रः ॐ गायानश्चिद्र आभुवदूदि सदा वृधः सखा गया सजिष्ठया वृता केतुमन्त्रः ॐ केतुं कृण्वन्न केतवे पेशो मर्जा अपेशसे सामुखद्भिरजायथाः अथ नवग्रहाधिदेवता मन्त्रः ईश्वरमन्त्रः ॐ द्रियं भगं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृद्योर्मुक्षीय मामृतात् उमामन्त्रः ॐ श्रीश्च ते लक्ष्मीश्च पत्न्या बहोरात्रे
पार्श्वे नक्षत्राणि रूपमश्विनौ व्याप्तम् इष्णन्निघाणामुम्म इघाण सर्वलोकम्म इघाण स्कन्दमन्त्रः ॐ यत्क्रन्दः प्रथमञ्जायमान उद्यन्समुद्रा दूतमापुरीघात श्येनस्य भक्षा हरेणस्य बाहु उपस्तुत्यं महीजादन्ते अर्भन्न विष्णुमन्त्रः ॐ विष्णोरराडमधिभिष्णो श्नप्त्रेष्ठो विष्णो स्यूरधिभिष्णोर्ध्रुवोधि वैष्णवमधिभिष्णवे त्वा ब्रह्मणो मन्त्रो ॐ आ ब्रह्मन् ब्राह्मण ब्रह्मवर्जसि जायतमाराष्ट्रे राजन्याः शूर इहभ्यो दिव्याधि महारथो जायतान् दोर्ध्रीधेनुर्बोढ नड्वानाशुः सप्तेः पुरन्धिर्जोग जिष्णुरधिष्ठाः सभेयो युवाद्यजमा नस्यभीरो जायदान्निगामे निगामेनः पर्जन्यो बरिघदुफलवद्यो न ओघदायः पच्यन्दां योगक्षेमो नः कल्पदाम् ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्भिधीमदः सुरुजोब्बेन आवह स बुध्न्या उपमा अस्य विष्ठाः शदज्जयोनिमसदज्जब्बिवः इन्द्रमन्त्रौ ॐ सजोः इन्द्रसगणो मरुद्भिः सोमं बिभवृत्रः शूरविद्वान् जाहि शत्रूङ्रपमृदो नूदस्वाः भयं कृणुहि विश्वतो नः ॐ त्रातरमिन्द्रमवित रमिन्द्रगुं हवे हवे सुबहगुं शूरमिन्द्रं वयामि शक्रम् पुरुहूतमिन्द्रगुं स्वस्ति नो मघवा धात्विन्द्रः यममन्त्रः ॐ जमायद्वा मघायद्वा सूर्यस्यद्वा तपसे देवस्द्वा सविता मध्वानग्दुवृथिव्याः सगुं स्पृशस्बाहि अर्चिरसि शोचिरसि तपोसि कालमन्त्रः ॐ कार्घिरसि समुद्रस्य त्वा क्षुत्या उन्नयामि समाभो अद्भिरग्मद समोघधिभिरोघधिः चित्रगुप्तमन्त्रः ॐ चिद्राभसो स्वस्दिदे पारमशीय
अथ प्रत्यधिदेवता मन्त्राः तत्रादौ अग्निमन्त्रः ॐ अग्निं दूदं पुरोदरे हव्यवाहमु बब्रुवे देवान्नासादया दिहा अपां स्थापनमन्त्रः ॐ अप्स्वन्तरामृतमप्शुभे गजमप मुषस्तप्रसद्दिक्वश्वा भवद वाजिनः देवीरापो यो व ऊर्मिः प्रदुर्देः ककुन्मान्वाजसास्ते नायम् वाजगुंसेत पृथिवी मन्त्रः ॐ स्यो न पृथिवीनो भव निक्षरा निवेशनि जच्छानः शर्म सप्रथाः विष्णुमन्त्रः ॐ इदं विष्णुर्बीजग्रमेद्रेध निदधे पदं मा समूढमस्य पाग्ं सूरे स्वाहा इन्द्रमन्त्रः ॐ त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहावगुं शूरमिन्द्रं माह्वयामि शक्रं पुरुहूतमिन्द्रगुं स्वस्ति नो मघवा धात्विन्द्रः इन्द्राणी मन्त्रः ॐ आदित्यैरात्स्नासीन्द्राण्या उष्णीखः पूखाधिघर्माय दिक्वा प्रजापतिमन्त्रः ॐ प्रजापदेन त्वदेतान्यन्यो बिज्वा रूपाणि परिता बभूव यत्कामाद्दे जुहोमस्दन्नो अस्दो आयामुमुख्य पिता सावज्य पिता भयगुं श्याम पतयोरयीणाम् सर्पमन्त्रः ॐ नमोऽस्तु सर्पेभ्यो जे के च पृथिवीमनु जेन्दरिक्षे जे दिविदेभ्यः सर्पेभ्यो नमः ब्रह्मणो मन्त्रः ॐ ब्रह्मयज्ञानं प्रथमं पुरद्दाद्भिजीमदः सुरुचोब्बेन आवह सबुध्न्या उपमा अस्य विष्ठाः सदश्च योनिमसदश्चब्बिवः अथ गणेशादि पञ्चदेवता मन्त्रः तत्रादौ गणपतिमन्त्रः ॐ गणानान्द्वा गणपदिग्वङ्गवामहे प्रियाणान्द्वा प्रियपदिग्वङ्गवामहे निधीनान्द्वा निधिपदिग्वङ्गवामहे वासो मम आहमजानि गर्भधम त्वमजादि गर्भधम् दुर्गामन्त्रः ॐ अम्बे अम्बिकेऽम्बालिके नमानयति कश्चन सदद्यज्वागाः सुहद्रीगाङ्गाम्बील वासिनीम्
वायुमन्त्रः ॐ भादो वामनो वागन्धर्वाः सप्त विगुंषदेः ते अग्रेष्वमयुञ्जंस्ते अस्मिन् जावामादधूः आकाशमन्त्रौ ॐ ऊर्ध्वा अस्य समिधो भवन्त्यूर्ध्वा शुक्रा शोचिग्वंश्यग्नेः द्युमत्तमासु प्रदीगस्य सूनोः ॐ घृतं घृतपावनः पिबत भसं भस पावनः पिबतान्तरिक्षस्य हविरजिज्वाः दिशः प्रदिश आदिश विदिश उद्दिश दिग्भ्यः स्वाहा अश्विनीकुमारमन्त्रः ॐ जावाङ्गश मधुमध्यश्विना सूनृतावति तया यज्ञं मिमिक्षतां मा वास्तोष्पतिमन्त्रः ॐ वास्तोक्पते प्रतिजानीयस्मान् स्वावेश अनमीवो भवानः जत्वे महे प्रतिदन्नो जुहह्व षण्णो भवद्विपदे षञ्चतुःपदे क्षेत्राधिपतिमन्त्रः ॐ नहिष्पशमविन्दन्नन्यमस्माद्वैश्व नरात्पुर एतारमग्नेः एमे नमभृधन्नमृता अमर्द्यं वैश्वानरं क्षैद्रजित्या यदेवाः अथ दिक्पालमन्त्राः तत्रादौ इन्द्रमन्त्रः ॐ त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहावगुं शूरमिन्द्रं मा वयामि शक्रं पुरुहूतमिन्द्रगुं स्वस्ति नो मघवा धात्विन्द्रः अग्निमन्त्रः ॐ त्वन्नो अग्ने तव देवपायुभिर्मघोनो रक्षतन्वश्च वन्द्या त्रातातो गस्य तनये गवामस्य निमेघगुं रक्षमाणस्तव ब्रते यममन्त्रः ॐ असिजमो अस्यादित्यो अर्वन्नधित्रितो गुह्येन ब्रतेन असि सोमेन समया बिपृक्त आहुस्ते त्रीणि दिवि वन्दनानि निरृतिमन्त्रः ॐ असुन्ववन्दमयजमान मिच्छस्तेनस्येत्य मन्विहितस्करस्य अन्यमस्मादिच्छसाद इत्यानमो देवि निर्हृते तुभ्यमस्तु वरुणमन्त्रः ॐ इमं मे वरुणश्रुधि हवमद्या च मृडय
त्वामावस्योराचके वायुमन्त्रः ॐ आनो नियुद्भिः शतिनीभिरध्वरग्वन् सहस्रिणीभिरूपयाहि यज्ञम् वायो अस्मिन् सवने मादयज्वजूयम् पाद स्वस्तिभिः सदा नः कुबेरमन्त्रः ॐ वायुगुं सोमभ्रदे तव मनस्तनूः बिभ्रदः प्रजावन्दः सचेमहि शिवमन्त्रः ॐ दमीशानं जगतस्तस्थुखस्वदिन् धियं जिन्वमवदे हूमहे भयं ऊघानो जथाभेदसामसद्वृधे रक्षिता पाजुरादब्धाः स्वस्तये ब्रह्ममन्त्रः ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्भिसीमदः सुरुचोब्बेन आवः सबुद्न्या उपमा अस्य विष्ठाः सदश्च जोनिमसदश्जब्बिवः अनन्तमन्त्रः ॐ स्योना पृथिविनो भवानृक्षरा निवेशनि जच्छानः शर्मसप्रथाः अथ क्षेत्रपालमन्त्रः ॐ न हि स्पशामविन्दन्नन्यमस्माद्वैश्वा नरात्पुर एतारमग्नेः एमे नमृधन्नमृता अमर्द्यम् वैश्वानरं क्षैत्रजिद्याय देवाः अथ अग्नेर्ध्यानमन्त्रः ॐ चत्वारि शृङ्गात्रयो अस्य पादाद्वे शीर्घे सप्ताहस्तासो अस्य त्रिधावद्धो वृघवो रोरवीति महो देवो मर्द्याङ्गाविवेश अथाष्टाहुतिमन्त्राः ॐ द्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो अभया शिशिष्ठाः जाजिढ्यो बह्नीतमः शोषुचानो विश्वा द्वेखागुंसि प्रमुमुग्ध्यस्मात् ॐ सत्वन्नो अग्ने भमो भवोति नेदिष्टो अस्या उघदोऽव्युष्टौ अवयक्ष्वनो वरुणगुं रराणोऽभिः मृडीगगुं सुहवो न एधि ॐ इमं मे वरुणश्रुधि हवमद्या च मृडय त्वामावस्युराचके ॐ दद्वादामि ब्रह्मणा बन्धमा नस्तदाशास्ते जजमानो हविर्भिः अहेडमानो वरुणे
हवाद्योरोषग्गुं समान आयुः प्रमोघे। ओम आयाश्चाग्ने शनाभिषद्दीपाश्च सत्यमित्वमया असि अयानो यज्ञं बाह्ययानो देहि भेघयज्ञं स्वाहा। ओम जेते शतं वरुणजे सहस्रंजज्ञाः पाशावितामहान्दः तेभिर्नो अद्यासवितोत विष्णुर्बिजुवे मुञ्जन्तु मरुदः स्वर्काः। ओम उदुत् तमं वरुणपाशमस्मदवा धमं विमध्यमग्गुं श्रथाय अधाभयमादिद्यब्रते तवानागसो आदितये श्याम। ओम भवतन्नः समनसौ सचेतसा बरेपसौ माग्यग्गुं हिग्गुं शिष्टं मायज्ञपतिञ्जात वेदसौ शिवौ भवतमद्यनः। अथ पूर्णाहुतिमन्त्राः। ॐ समुद्रादूर्मिर्मधुमा उदारदुपाग्गुं शुना सममृतद्वमानट घृतस्य नाम गुह्यञ्जदद्दि जिह्वा देवानामृतस्य नाभिः। ॐ भयन्नाम प्रभवाम घृतस्यस्मिन्यज्ञे धारयामानमोभिः उपब्रह्माशृणवत्सस्यमानं चतुः शृङ्गोपमिद्गौर एतत्। ॐ चत्वारि शृङ्गात्रयो अस्यापादा द्वे शीर्घे सप्तहस्तासो अस्य त्रिधावद्धो वृषभो रोरवीदिमहो देवो मर्त्यान्नाविवेश। ॐ त्रिधाहिदं पणिभिर्गुह्यमानङ्गविदे वासो घृतमन्वविन्दन्न इन्द्र एकग्गुं सूर्य एकञ्जजानब्बेन देकग्गुं स्वधयानिष्टतक्षोः। ॐ एता अर्षन्ति हृद्यात् समुद्राच्छतब्रजा रिपुणानाब्बचक्षे घृतस्य धारा अभिचाकशीमि हिरण्ययो बेदतो मध्य आसाम। ॐ सम्यक् श्रवन्ति सरितो नधेना अन्तर्हृदा मनसा पूयमानाः एते अर्घन्त्युर्मयो घृतस्य मृगा इव क्षिपणो रीघमाणाः। ॐ सिन्धोरिव प्राध्वने
शुगदासो बाद प्रमियः पतयन्ति यह्वाः घृतस्याधारा अरुघो न बाजे काष्ठाभिन्दन्नूर्मिभिः पिन्वमानः ॐ अभिप्रवन्दसमने भजोघाः कल्याण्यः स्मयमानासो अग्निम् घृतस्य धाराः समिधो न सन्तता जुघाणो हर्जति जातवेदाः ॐ कन्या इव वहतु मे तवा उ अन्यञ्जाना अभि च कषेमि यत्र सोमः सूयते यत्र यज्ञो घृतस्य धारा अभि तत्पवन्दे ॐ अभ्यर्घता शुष्टुतिङ्गभ्यमाजिमस्मासु भद्राद्रविणानि धत्त इमं यज्ञं नायत देवतानो घृतस्य धारा मधुमत्पवन्दे ॐ धामन्दे विश्वं भुवनमधिश्रित मन्दः समुद्रे हृद्यन्तरायुगे अपामनीके समिधे य आभृतस्तमश्याम मधुमन्तन्त ऊर्मिम् ॐ पुनस्त्वादित्या रुद्राभवः समिन्धदां पुनर्ब्रह्माणो बसुनीधयज्ञैः घृतेन त्वं तन्वं वर्धयस्व सत्याः सन्तु जजमानस्य कामाः ॐ पूर्णाधर्वे परापद सुपूर्णा पुनरापद वष्णेव विग्रीणावः इह मूर्जग्गुं शतक्रतो स्वाहा।